उन्मिषन्तमिवोद्धूतैर्लोचनैरिव धातुभिः दोयौकनिव स्वानैर्मन्दैर्प्रादितमिव शर्वतः प्रगतिमिव विस्पष्टैर्नानाप्रस्रवणस्वनैः देवतारुप्रत्युच्छ्रैरुद्वबाहुमिव स्थितम् प्रभातजलनिर्घोषैर्भ्राकृष्टमिव शर्वतः वेपमानमवेश्यामैः कम्पमानैः शरद्गणैः वेणुभिर्मारुतोद्धूतैः कूजन्तमिव कीचकैः निःश्वसन्तमिवाशमर्षाद्घोरैराशुविशोद्दमैः नीहारकृतगम्भीरैर्ध्यायन्तमिव गह्वरैः मेघपादनिभैपादैः प्राकरान्तमिव सर्वतः जृम्भमाणमिवाकाशे शिखरैर्प्रसालिभिः गूढैश्च बहुधा गीर्णैः शोभितं बहुगन्धरैः शालदालश्वगर्णैश्च वंशश्चैः बहुभिर्वृतं लताविदानैर्विदधैः पुष्पवद्भिरलङ्कृतं नानानां मृगगणान् कीर्णं दातुनिष्यन्तभूषितं बहुप्रसवनो भेदं शिलासञ्जयसङ्कटं महर्षि यक्षगन्धर्व किन्नरोगसेवितं लतापादपसम्पादं सिंहाद्यूक्षितगन्धरं व्याघ्रशृङ्गसमाकीर्णं स्वादुमूलबलोदकं तमारुरोह हनुमान् पर्वतं प्लवगोत्तमम्।